भवान् रेकार्डिंग् आरम्भं करोतु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति चरणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। इदानीं यदा केचन ह्यः तु कदाचित् न स्युः, ह्यः नासन्, तर्हि तेषां कृते एकं सूचनां दत्त्वा अग्रे गच्छामि। अस्माकं वर्गः तु सिद्धान्तकौमुदी आधारेण भवति, परन्तु ततः पूर्वं विषयप्रवेशाय कृतन्तस्य प्रपञ्चः कः, तत्र कथं भवति इति विषये किञ्चित् पूर्वपीठिकाम् अहं कुर्वन् अस्मि। तदनन्तरं वयं साक्षात् सिद्धान्तकौमुदी बालमनोरमा सहितस्य अध्ययनस्य आरम्भं कुर्मः। तर्हि आरम्भस्तरे केचन पूर्वतन अभ्यासः न स्यात् इति कृत्वा तेषां रूपपरिचयं, कृदन्तप्रयोगाणां रूपपरिचयः इति तत्र मया आरब्धः ह्यः। सः विषयः अद्यापि अनुवर्तते, अर्थात् कृदन्तरूपाणां परिचयः इति विषयः पुनः अद्य अनुवर्तते। वयं ह्यः यावत्पर्यन्तं दृष्टवन्तः ततः वयम् अग्रे गच्छामः। तत्र एवमस्ति, ह्यस्तनवर्गे किञ्चित् ह्यस्तनवर्गस्य किञ्चित् पूर्वतः, अर्थात् यत्र वयम् अहम् अन्तिम स्लैड् स्थापितवान् ततः न करोमि, किञ्चित् इतः किञ्चित् स्लैड् द्वयं पूर्वं करिष्यामि। तेन किञ्चित् अद्य ये भवन्ति तेभ्यः लाभाय भवति। यदा वयं सार्वधातुकविषये उक्तवन्तः, अर्धधातुकविषये उक्तवन्तः, भवन्तः स्मरन्ति। धातवः केवलं पश्यामः, धातवः औपदेशिकाः धातवः, सनादिप्रत्ययान्ताः धातवः। तत्र औपदेशिकाः धातवः नाम पाणिनिना धातुपाठे निर्दिष्टाः भूप्रभृतयः वा सदृशाः धातवः, क्रियावाचकाः। भुवादिगणपठितत्वे सति क्रियावाचकत्वं धातुत्वम् इति तत्र लक्षणं। तत्र भुवादिगणपठितत्वे सति क्रियावाचकत्वम् इति अस्ति। तत्र भुवादिगणेऽपि भवति, तदनुसरसः तत्र क्रियावाचकत्वं भवति, भुवादिगणे भवति। ते औपदेशिकाः धातवः, यदा भू एध इत्यादयः। सनादिप्रत्ययान्ताः धातवः इति अन्ये केचन धातवः। तत्र नामरूपाणि भवन्ति आदौ, ततः पुनः प्रत्ययाः भवन्ति, तदनन्तरं पुनः ततः धातुसंज्ञा भवति। यदा सन् क्यच् इत्यादि तत्र 12 प्रत्ययाः भवन्ति। एते प्रत्ययाः येभ्यः शब्देभ्यः भवति, तस्मात् पुनः तस्य धातुसंज्ञा भवति। उदाहरणाय अहं ह्यः उक्तवान्, पुत्रम् आत्मनः इच्छति इति एकः प्रयोगः। पुत्रम् आत्मनः इच्छति इति प्रयोगे तत्र कथं भवति? तत्र निरञ्जन कृपया मम पुनरपि निवेदनं, भवतां कृपया भवतां म्यूट् कुर्वन्तु, सर्वे मैक् म्यूट् कुर्वन्तु। भवन्तः विपरीतं कुर्वन्ति, वीडियो आफ् स्थापयन्ति, मैक् आन् स्थापयन्ति, विपरीतं करोतु। वीडियो आन् स्थापयतु, मैक् आफ् करोतु। प्रातःकालः गृहे अपि कार्याणि भवन्ति, पात्राणां कोलाहलः, प्रेशर् कुकर् ध्वनिः इत्यादिकं भवति। तर्हि तत् वस्तुतः व्याकरणपठने पार्श्वसङ्गीतस्य आवश्यकता नास्ति। अत्र वस्तुतः सोलो म्यूजिक् चलति, अत्र अन्यथा किञ्चित् ग्रूप् म्यूजिक् न योग्यम् अत्र। अस्तु, पुत्रम् आत्मनः इच्छति इत्यत्र पश्यतु, पुत्रम्
इति तस्मात् पुत्रशब्दात् क्यच् इति प्रत्ययः भवति। वस्तुतः पुत्रशब्दः इति प्रातिपदिकमस्ति तत्र पुत्र इति प्रातिपदिकं भवति, तस्मात् क्यच् प्रत्ययः भवति। तर्हि पुत्रीय इति तत्र प्रातिपदिकं भवति, पुनः पुत्रीय इति भवति। तर्हि पुत्रीय इति शब्दस्य पुनः किं भवति, तस्य धातुसंज्ञा भवति। एवं पुत्रीय इति एवं सन् क्यच् इत्यादि 12 प्रत्ययः मया ह्यः विवृतमस्ति। एतत् पुनरपि एकवारं पुनस्मारणाय। तत्र एवमस्ति, एते 12 प्रत्ययाः। तत्र मम ह्यः विवरणसन्दर्भे तत्र अत्र लिखितानुसारं तत्र एक णिङ् इति तत्र द्विवारम् आगतमासीत्। वस्तुतः तत्र णिङ् नास्ति, मुद्रणदोषः आसीत्, तत्र यङ् इति अस्ति। सन् क्यच् काम्यच् क्यङ् क्यश् णिङ् यङ् णिच् यक् आय यङ् क्विप् इत्यादयः एते प्रत्ययाः भवन्ति। एते 12 प्रत्ययाः भवन्ति। एते 12 प्रत्ययाः तत्र भवन्ति। तर्हि एते प्रत्ययाः यस्माद् भवन्ति ते अपि तत्र किं भवति, धातुसंज्ञकाः भवन्ति इति अस्ति। प्रत्ययविषये मया ह्यः प्रतिपादितम्। आहत्य तत्र अष्टाध्याय्याः प्रत्ययः इति प्रत्याययन्ति अर्थम् इति प्रत्ययाः। तत्र अनन्तरं तस्मिन् विषये मया उक्तं, तत्र तृतीयाध्याये चतुर्थाध्याये पञ्चमाध्याये अष्टाध्यायी ग्रन्थस्य तत्र प्रत्ययाः उच्यन्ते। तस्मात् एते अध्यायाः प्रत्ययाध्यायाः इति कथयन्ति, अर्थकथयन्ति। कुत्र, अष्टाध्यायी ग्रन्थस्य। ह्यः विवृतमिति अग्रे गच्छामि। धातुभ्यः विधीयमानाः प्रत्ययाः के? तिङ् प्रत्ययाः भवन्ति, कृत् प्रत्ययाः भवन्ति, तदनन्तरं विकरण प्रत्ययाः भवन्ति, अन्ये केचन धातु प्रत्ययाः भवन्ति। इदानीं वयम् इतः किञ्चित् विषयं वयं पुनः एतदपि मया प्रतिपादितं। प्रत्ययाः वस्तुतः यदा इदानीं तिङ् विषय प्रत्यय यदा धातुभ्यः ये प्रत्ययाः भवन्ति तेषां विषये इदानीं किञ्चित् विषयः मर्यादितः। इतः ये धातवः भवन्ति, धातुभ्यः ये प्रत्ययाः भवन्ति ते द्विधा, सार्वधातुकप्रत्ययाः आर्धधातुकप्रत्ययाः इति द्विधा भवन्ति। तत्र सार्वधातुकप्रत्ययाः इति धातोः इत्यधिकारे एष विषयः। धातोः इति अधिकारः, धात्वधिकारे एते प्रत्ययाः भवन्ति। सार्वधातुकप्रत्ययाः, सार्वधातुकप्रत्ययस्य लक्षणं नाम तिङ् प्रत्ययाः एते भवन्ति, ते सार्वधातुकाः। षित् प्रत्ययाः एते भवन्ति, ते अपि सार्वधातुकाः। षित् प्रत्ययः इत्युक्ते यस्मिन् प्रत्यये षकारः इत् भवति सः प्रत्ययः षित् प्रत्ययः इत्युच्यते। यदा उदाहरणं शत्रुप्रत्ययः, शानच् प्रत्ययः इत्यादयः षित् प्रत्ययाः भवन्ति। इति सार्वधातुकप्रत्ययाः। अन्ये तिङ्भिन्नाः षिद्भिन्नाः ये प्रत्ययाः भवन्ति ते आर्धधातुकाः प्रत्ययाः। यदा उदाहरणं तप् प्रत्ययः, क्तवतु प्रत्ययः, तव्यत् प्रत्ययः, अनियर् प्रत्ययः, एते सर्वे आर्धधातुकसंज्ञकाः भवन्ति। तर्हि धात्वधिकारे ये प्रत्ययाः भवन्ति, धातुभ्यः ये प्रत्ययाः भवन्ति, तेषाम् एवमस्ति विभागद्वयम्। केचन सार्वधातुकप्रत्ययाः, केचन आर्धधातुकप्रत्ययाः इति विभागद्वयम्। तत्र तिङ्षित् सार्वधातुकम् इति नियमः, तिङ्षित् सार्वधातुकम् इति तत्र नियमः। तदनन्तरं पुनः तदितर ये प्रत्ययाः भवन्ति ते सर्वे प्रत्ययाः आर्धधातुकप्रत्ययाः इत्युच्यन्ते। तव्यत्, अनियत्, भवतु, त्वा, ल्य, तुमुन् इत्यादयः प्रायेण 15,100 प्रत्ययाः तत्र भवन्ति आर्धधातुकप्रत्ययाः इति। तत्र कृत् प्रत्ययाः तत्र 15,100 कृत् प्रत्ययाः आर्धधातुकसंज्ञाः प्रायेण तत्र एकं वा द्वौ इतस्ततः भवितुमर्हति। लिट्, आशीर्लिङ् इत्यादि केचन लकारापि आर्धधातुकसंज्ञकाः सन्ति। तस्य विषये इदानीम् अस्माकं विषयः नास्ति, सः भिन्नः विषयः। संज्ञाप्रयोजनम् इतः अस्माभिः ह्यः यदा अत्र सामान्यतः अत्र कुत्रापि वयं ह्यः समापितवन्तः, परन्तु वयम् इतः किञ्चित् पश्यामः। तत्र एवमस्ति, पश्यतु, अहं ह्यः अपि उक्तवान्,
संज्ञा प्रयोजनम् अर्थात् सार्वधातुक संज्ञा इति तेन किं कः लाभः आर्धधातुक संज्ञा इति तत्र प्रत्ययानां तथा भवति तेन कः लाभः इति विषये अस्माभिः चिन्तनीयमस्ति। तर्हि एतस्य सर्वस्य अहं यत्किमपि अत्र प्रतिपादयामि तत्सर्वं वयम् इदानीं दिनद्वयानन्तरं यदा वयं ग्रन्थस्य आरम्भं कुर्मः तत्र सप्रमाणं तस्य शास्त्रं किमस्ति तस्य सूत्राणि कानि इति विषये तु अहं तत्र प्रतिपादयामि। अत्र केवलम् उपरितनदर्शनम् एक बर्ड्स् व्यू इति वयं वदामः अर्थात् एक किं तस्य अर्थः एक एक विहगवीक्षणम् इति अस्ति तदेव अस्ति एतत्। वस्तुतः अत्र अन्तः गत्वा तत्र शास्त्रे केन सूत्रेण किं विधीयते इति सर्वं वयं तदस्माकम् अग्रिमवर्गेषु भवति। अत्र तु किं भवन्तः वदन्तु विहगवीक्षणम् इति वदतु अथवा सिंहावलोकनम् इति वदतु तदेव चलति इति। अत्र वस्तुतः अन्तः गत्वा न तदनन्तरं वर्गः। एतत् केवलम् अड्वर्टैस्मेण्ट् अस्ति। इगन्धस्य अङ्गस्य गुणः इति अस्ति। इगन्धस्य अङ्गस्य अर्थात् तत्र किं भवति इकारान्तस्य अङ्गस्य तत्र किं प्रयोजनम् इति उच्यते। तत्र सार्वधातुक संज्ञा अनन्तरम् आर्धधातुक संज्ञकाः तत्र प्रत्ययाः भवन्ति परतः। तर्हि किं भवति यदा अङ्गस्य इकारस्य एकारादेशः भवति। यदा उदाहरणं तत्र चि इति धातु चि धातोः तव्यप्रत्ययः भवति। तव्यप्रत्ययः सार्वधातुकः वा आर्धधातुकः भवन्तः चिन्तयन्तु। आर्धधातुकः अस्ति कारणं तत्र तत् तिङपि नास्ति षित्तपि नास्ति तिङपि नास्ति षित्तपि नास्ति तेन कारणेन तव्य इति प्रत्ययः आर्धधातुकः। तर्हि आर्धधातुक सार्वधातुक प्रत्ययः वा भवतु आर्धधातुक प्रत्ययो वा भवतु इगन्तस्य अङ्गस्य तु गुणः भवत्येव। तत्र नियमः अस्ति सार्वधातुक आर्धधातुकयोः इति। सूत्रं तु अनन्तरं वदिष्यामि अहं। सूत्रविवरणं करिष्यामि। सूत्रविवरणं किञ्चित् अग्रे। छि अनन्तरं तव्य चेतव्य इति प्रयोगः भवति। चेतव्य इति प्रातिपदिकं भवति। चेतव्यम् इति तत्र नपुंसकलिङ्गे तस्य प्रयोगः भवति चेतव्यम् इति। तदनन्तरम् अत्र केवलं प्रातिपदिकमेव दत्तमस्ति चेतव्य इति। भवता एवं न चिन्तनीयं चेतव्य इति रूपं न भवति सिद्धरूपं तु न भवति। चेतव्य इति केवलं प्रातिपदिकं। तदनन्तरं तस्य लिङ्गानुसारं पुनः अग्रे तस्य प्रत्ययादिकं भूत्वा वर्ण शब्दः भवति। उकारान्तस्य अङ्गस्य किं भवति इति उक्तम् ओ इति आदेशः भवति। यदि उकारान्त धातु भवति चेत् श्रु इति उकारान्त धातु श्रु इति उकारान्त धातु भवति चेत् तस्मात् तव्य प्रत्ययः भवति। तव्य प्रत्ययः भवति चेत् सः अर्धधातुक प्रत्ययः। तेन श्रु इत्यस्य उकारस्य ओकारः भवति श्रोतव्य इति रूपम् इति प्रातिपदिकं भवति। तदनन्तरम् अग्रे अपि अस्ति ऋकारान्तस्य अङ्कस्य चेत् यदि कृ इति धातु भवति कृ इति धातु भवति चेत् तत्र ऋकारस्य स्थाने अर इति गुणः भवति। ऋ इत्यस्य उरण्ड्रपरः इति नियमः। उरण्ड्रपरः इति नियमानुसारं ऋकारस्य स्थाने यः गुणः भवति सः गुणः रपरः भवति। तेन कारणेन कृ इति ऋकारस्य स्थाने अर इति भवति। अर इति भवति चेत् कर तव्य कर्तव्य इति प्रातिपदिकं भवति। लघुपथगुणः इति अपरः लाभः। लघुपथगुणः इत्युक्ते तत्र धातोः यदा उभधा अलो अन्त्यात् पूर्व उपधा इति नियमः। अलो अन्त्यात् पूर्व उपधा अन्तिम अल् अन्तिमवर्णः तस्य पूर्वतन यः स्वरः भवति तस्य किं भवति तस्य उपधा संज्ञा अस्ति। यदा उपधायाः यदि लघु उपधा भवति तत्र गुणः भवति। यदा उदाहरणाय पश्यतु लिघधातु भवति। लिघधातु अन्तिमवर्णः खकारः तस्य पूर्वतन स्वरः इकारः। तर्हि तत्र इकारः तत्र उपधायाम् अस्ति लघु अस्ति तत्र तस्य गुणः भवति। तर्हि लेख इति भवति। तर्हि लिख इत्यस्य स्थाने लेख इति गुणः भवति। एकारः लेखितव्य इति प्रातिपदिकं भवति। तत्र तदेव लघुपथगुणः इति भवति। एतद् सर्वं पारिभाषिकसंज्ञा अस्ति। पारिभाषिकः शब्दः पुगन्धलघुपथस्य इति सूत्रं भवति। तत्र पुगन्धलघुपथस्य इति सूत्रविषये सूत्रार्थं तु अनन्तरं। ह्रस्वस्य उकारस्य किं भवति उपधास्तस्य ह्रस्वस्य उकारस्य ओ इति आदेशः भवति। यदा बुधधातोः अन्तिमः वर्णः धकारः धकारात् पूर्ववर्णः उकारः अत्र उपधायाम् उकारः अस्ति। उकारस्य पुनः किं भवति गुणः भवति। उकारस्य गुणः भवति चेत् ओकारः भवति बोद्धव्य इति प्रातिपदिकं भवति।
रैट् अग्रे ह्रस्वस्य ऋकारस्य अपि गुणः भवति यदा व्रत इति धातु वर्तते वृत धातोः ऋकारः उपधायाम् अस्ति ऋकारस्य स्थाने अर इति गुणः भवति तर्हि वर वर्तितव्यम् इति तत्र रूपं भवति पश्यतु अत्र कुत्रचित् सर्वत्र कुत्रचित् कित् यदा कुत्रचित् गुणवृद्धिनिषेधः अपि अस्ति गुणनिषेधः कुत्रचित् अस्ति यदि प्रत्ययः कित् भवति अथवा यदि प्रत्ययः ङित् भवति तर्हि तत्र किं भवति तत्र गुणनिषेधः अस्ति यदा उदाहरणाय क्तः प्रत्ययः क्तवतु निष्ठा प्रत्ययौ कदा अनन्तरं कदावतु उभयत्रापि किं भवति ककारः इत् अस्ति यदा क्त इति प्रत्यये ककारः इत् भवति तकारः अवशिष्यते कदवतु इति प्रत्ययेपि एवमेव अस्ति तर्हि एते प्रत्ययाः यत्र कित् प्रत्ययाः भवन्ति अथवा ङित् प्रत्ययाः भवन्ति ततः किं भवति तत्र गुणनिषेधः अस्ति किमिति च इति तत्र नियमः अस्ति गुणनिषेधः चि अनन्तरं त इति तत्र पश्यतु यदा पूर्वं वयं दृष्टवन्तः चीतव्य अस्ति चेत् चेतव्य इति गुणः आसीत् परन्तु अत्र ची कृत इत्युक्ते किं भवति ककारः आगतः कित् अस्ति ककारः इत् अस्ति अनुबन्धः ककारः तर्हि तत्र किं भवति ची इत्यस्य स्थाने तत्र गुणः न भवति सार्वधातुक अर्धधातुकयोः इति यः गुणः भवति तस्य गुणस्य अत्र निषेधः भवति गुणनिषेधः इत्युच्यते तत्र कित् ङित् भवति गुणनिषेधः भवति लघुपथगुणनिषेधः अपि भवति यदा उदाहरणाय पूर्वं वयं दृष्टवन्तः लिखधातोः तव्यप्रत्ययः कृतः चेत् तत्र लेखितव्य इति अस्माभिः दृष्टं परन्तु अत्र तथा न भवति लिखधातोः क्त्व प्रत्ययः भवति चेत् तत्र गुणः भवितुम् अर्हति परन्तु तस्य गुणस्य निषेधः भवति गुणनिषेधः भवति चेत् तत्र लिखित्वा इति रूपं भवति इति द्वितीयः विषयः तृतीयः विषयः सम्प्रसारणम् इति विषयः सम्प्रसारणम् इति भवन्तः जानन्ति किं भवति यदा इग्यणः सम्प्रसारणम् इति नियमः इग्यणः सम्प्रसारणम् इति अर्थात् इकः यदा इकोयणचि इति भवन्तः जानन्ति इकोयणचि इत्यस्य विपरीता प्रक्रिया भवति इकोयण इकः स्थाने यण् भवति चेत् यण् सन्धि इति वदति यणः स्थाने इक् भवति इति सम्प्रसारणं भवति तत्र पश्यतु यकारस्य स्थाने इकारः इति आदेशः भवति तत्र पश्यतु यज् धातोः किं भवति यज् धातोः यक् प्रत्ययः भवति चेत् यकारस्य स्थाने इकारादेशः भवति तत्र इज्या इति रूपं भवति इज्या इति भवति यकारस्य स्थाने यज् इति यकारस्य स्थाने इकारादेशः भवति इज्या इति रूपं भवति वकारस्य स्थाने किं भवति उकारादेशः भवति वकारस्य स्थाने उकारादेशः भवति वकारस्य स्थाने उकारादेशः भवति चेत् यदा वच् इति अस्ति वच इत्यस्मात् किं भवति वच इत्यस्मात् यक् प्रत्ययः भवति चेत् तत्र वकारस्य स्थाने उकारः भवति तर्हि उच्य इति रूपं भवति तदनन्तरं रेफस्य स्थाने ऋकार इत्यादेशः भवति यदा प्रच्छ इति अस्ति प्रच्छ इत्यस्य स्थाने यक् प्रत्ययः भवति तर्हि किं भवति पृच्छ इति तत्र यः रेफः भवति तस्य रेफस्य स्थाने किं भवति तत्र ऋकारादेशः भवति एवम् एषः अपि तत्र कश्चन विषयः अस्ति अत्र पश्यतु सार्वधातुकसंज्ञकाः अनन्तरम् आर्धधातुकसंज्ञकाः भवन्ति तर्हि तत्र किं किं भवति इति विषयः अत्र अस्ति पश्यतु सार्वधातुकसंज्ञकाः भवन्ति चेत् इगन्तस्य अङ्कस्य गुणः भवति पूर्वं प्रतिपादितविषयाणाम् एकत्रीकृत्य दर्शयामि इगन्तस्य अङ्कस्य गुणः भवति लघुपथगुणः भवति प्रायः इडागमः न भवति तत्र सार्वधातुकप्रत्ययाः भवन्ति चेत् इट् इति आगमः न भवति सामान्यतः कुत्रचित् भवति सम्प्रसारणकार्यं भवति एजन्तानां धातूनां
आकारादेशः न भवति तादृशनियमः अस्ति तद् भवन्तः नोट् कृत्वा स्थापयन्तु अग्रे पश्यामः उदाहरणसहितम् अहं दर्शयामि एजन्तानां धातूनाम् आकारादेशः न भवति विकरणप्रत्ययस्य अपेक्षा नास्ति इति सार्वधातुकसंज्ञकाः यदि परे भवन्ति तर्हि एते अंशाः किञ्चित् मनसि स्थापनीयाः आर्धधातुकसंज्ञकाः प्रत्ययाः यदि परे भवन्ति इगन्धस्य अङ्गस्य गुणः भवति लघुपथगुणः भवति इडागमः भवति तत्र निश्चितरूपेण इडागमः भवति आर्धधातुकस्य इड्वलादेः इति तत्र नियमः अस्ति सामान्यतः वलादिप्रत्यये परे आर्धधातुकस्य इडागमः भवत्येव सम्प्रसारणकार्यं सम्भवति अनन्तरं पुनः एजन्तानां धातूनाम् आकारादेशः भवति अनन्तरं विकरणप्रत्ययस्य तत्र अपेक्षा नास्ति विकरणप्रत्ययस्य तत्र अपेक्षा नास्ति इति एते विषयाः तत्र चिन्तनीयाः विषयाः अग्रे गच्छामः इदानीम् इडागमः कदा भवति इति विषयः एतस्य सर्वस्य विषये शास्त्रमस्ति पूर्वमेव उक्तवान् सामान्यम् उपरितनं रूपं दर्शयामि पश्यतु प्रत्ययः आर्धधातुकसंज्ञः अपेक्षते इडागमः कुत्र भवति इडागमनिमित्तम् आर्धधातुकः संज्ञः प्रत्ययः परे भवति चेत् इडागमः भवति यदा इट् इति आगमे इ इति अवशिष्यते डकारः इत् भवति इटागमे डकार तत्र इट् डकारः इत् भवति तत्र पश्यतु यदा प्रत्ययः आर्धधातुकसंज्ञः स्यात् यथा क्त्वा अनन्तरं तुमुन् क्ता क्तवतु इत्यादयः यदा तत्र एते सर्वे भवन्ति आर्धधातुकप्रत्ययाः भवन्ति एते सर्वे क्त्वा क्तुमुन् क्ता क्तवतु इत्यादयः कारणं प्रत्यय अवगमनाय सरलता अस्ति तत्र केवलं तिङ् प्रत्ययाः भवन्ति अनन्तरं षित् प्रत्ययाः भवन्ति शकारः इति भवति चेत् अन्ये सर्वे आर्धधातुकप्रत्ययाः भवन्ति इत्युक्ते कृत्प्रत्ययेषु अत्यधिकं प्रत्ययाः 115 प्रत्ययाः आर्धधातुकसंज्ञकाः भवन्ति प्रायेण पठ इति धातु तस्मात् त्वा इति प्रत्ययः क्त्वा अस्ति परन्तु ककारः इत् अस्ति तर्हि आर्धधातुकप्रत्ययः अस्ति इति कृत्वा तत्र किं भवति इडागमः भवति चेत् तत्र पठित्वा इति रूपं भवति वयं जानीमः वयं पठ धातोः क्त्वप्रत्यये पठित्वा इति वयं वदामः तस्य कारणम् एतदस्ति तत्र इकारः तत्र भवति पठित्वा इति इडागमः भवति तत्र तदनन्तरं टित् प्रत्ययः अस्ति इति कृत्वा टिदागमः अस्ति इति कृत्वा सः आदौ भवति तेन तत्र पठित्वा इति रूपं भवति तत्र तदनन्तरं पुनः पश्यतु अन्यः प्रत्ययः तुमुन् प्रत्ययः अपि एवमेवं भवति तत्र पठ धातोः तुम् इति अवशिष्यते तुमुन् प्रत्यये तुम् इति अनुबन्धलोपे तुम् इति भवति तर्हि तत्रापि एवमेव भवति आर्धधातुकप्रत्ययः अस्ति इति कृत्वा इडागमः पठितुम् इति रूपं भवति नेक्स्ट वयं पश्यामः अग्रे पश्यतु पठ अनन्तरं क्तप्रत्ययः भवति चेत् किं भवति तत्रापि एवमेव समानः नियमः तप्रत्ययः आर्धधातुकः प्रत्ययः भवति इति कृत्वा तत्रापि इडागमः भवति तदनन्तरं पुनः अग्रे वयं पश्यामः तत्र पठ क्तवतु अत्र चत्वारः प्रत्ययाः मया सूचिताः ते एव अत्र उदाहरणे वयं उदाहरणार्थं वयं तान् एव प्रत्ययान् स्वीकृतवन्तः क्त्वा तुमुन् क्ता क्तवतु क्तवत् इति अवशिष्यते अनुबन्धलोपे तवत् इति अवशिष्यते तत्रापि इडागमः भवति तत्रापि किं भवति पठितवत् इति रूपम् इति प्रातिपदिकं भवति अत्र सर्वत्र अहं प्रातिपदिकमेव दत्तवान् अस्मि परन्तु पठित्वा पठितुम् इत्यादि स्थानेषु रूपम् अव्ययरूपम् अस्ति इति कृत्वा तदेव अग्रे रूपमपि भवति परन्तु पठितवत् इत्यादि स्थानेषु तत्र विशेषणानुसारं तत्र एतस्य परिवर्तनं भवति अस्तु अग्रे गच्छामः यदा इदानीं तत्र अजादीनां प्रत्ययानां तत्र एवमपि अस्ति
तत्र सामान्यतः व्यञ्जनादिप्रत्ययः यदा परे भवति यकारं विहाय यकारः परे भवति चेत् न तत्र प्रत्ययः व्यञ्जनादिः एव अपेक्षते अर्थात् परे यः प्रत्ययः भवति अर्धधातुकप्रत्ययः सः व्यञ्जनादिः भवेत् अर्थात् व्यञ्जनेन आरम्भः भवति हलादि प्रत्ययः भवेत् हलादि प्रत्ययः भवति चेदेव किं भवति इडागमः भवति यदा अजादि प्रत्ययः भवति तर्हि इडागमः न भवति यकारयादि प्रत्ययः अस्ति चेदपि न भवति यकारादि प्रत्ययः भवति चेदपि न भवति तत्र पश्यतु उदाहरणाय पठ धातोः वयं त्वा इति प्रत्ययं कृतवन्तः तर्हि पठ धातोः त्वा प्रत्यये पठित्वा इति रूपं भवति पठित्वा इति रूपं भवति तत्र इडागमः भवति द्वितीयम् उदाहरणं पठ धातु तुम् इति अस्ति तर्हि तुम् इति अस्ति चेत् तत्रापि एवमेव भवति इकारः इडागमः भवति तर्हि तत्र पठितुम् इति रूपं भवति पश्यतु इदानीम् एकं वयम् आनीतवन्तः एकः प्रत्ययः तत्र अस्ति अनीय इति दृश्यते अनीय इति अनीयर् इति प्रत्ययः अनुबन्धलोपे अनीय यदा वयं पठामः अग्रे तव्य अनीयर् इति सूत्रमस्ति यदा तत्र अनीयर् इति प्रत्ययः अनीय इति प्रत्ययः कदाचित् भवन्तः जानन्ति करणीयं पठनीयं रमणीयम् इत्यादि रूपाणि भवन्ति तत्र प्रत्ययः अस्ति अनीय इति प्रत्ययः अनीयर् इति मूलप्रत्ययः परन्तु अनुबन्धलोपे अनीय इति अवशिष्यते तर्हि पठ इति अस्ति पठ इति अनन्तरं तत्र अनीय इति पठनीय इति प्रयोगः भवति पठनीय तत्र इडागमः न भवति इति वैशिष्ट्यम् इडागमः न भवति किमर्थं तत्र अजादि अस्ति इति कृत्वा अजादि प्रत्ययः अस्ति इति कृत्वा तत्र किं नास्ति तत्र इडागमः नास्ति पठनीय इति भवति पठनीय इति रूपं न भवति अनन्तरं याति प्रत्ययेपि एवं नियमः भवति पठ अनन्तरं य इति प्रत्ययः भवति यकारादि तत्रापि इडागमः नास्ति पाठ्य इति तत्र रूपं भवति प्रक्रियां वयम् अनन्तरं पश्यामः तर्हि एवमस्ति पश्यतु धातुः प्रत्ययः च उभयमपि इडागमस्य कृते अनुकूलं भवति यदा तत्र धातोः तत्र धातुः अपि तत्र महत्त्वपूर्णः अस्ति धातोरपि तत्र द्रष्टव्यमस्ति प्रत्ययस्यापि एतत् करणीयं भवति तत् आधारेण तत्र किं भवति तत्र इडागमः भवति वा न वा इति भवति तर्हि पठ धातु त्वा पठित्वा तत्र इडागमः भवति तत्र पठ धातु अनीय तत्र पठनीय इति भवति तत्र न भवति कृ धातु भवति ऋकारान्त धातु भवति तत्र त्वा इति भवति कृत्वा भवति न भवति कृ धातु तत्र अनीय इति भवति तत्र करणीय इति भवति तत्रापि न भवति तर्हि एतत् कथं भवति एतस्य नियमः कः एतत् सर्वम् अस्माभिः शास्त्रात् वयं पठामः कृत् प्रत्ययाः इति विषयः इदानीं वयं जानीमः पाणिनेः अष्टाध्याय्यां तत्र किमस्ति वयं वदामः यदा यदा आचार्यस्य कश्चन सम्प्रदायः किमस्ति तत्र सामान्यनियमाः अनन्तरम् अपवादनियमाः सामान्यनियमानाम् अनन्तरम् अपवादनियमानामेव आधारेण पूर्णं व्याकरणं प्रवर्तते कारणं प्रतिपदशब्दः इति प्रतिपदपाठनं पठनम् इति तु न भवति प्रतिपदपठनम् इति न शक्यते तेन कारणेन तत्र आचार्यः सरल उपायान् स्वीकरोति तत्र भिन्नभिन्नप्रत्ययाः तत्र प्रत्ययेषु यदा यदा वयं जानीमः तत्र कृत् इति एक प्रकारः प्रत्ययः इति क्रियाविशेषणानि भवन्ति कृत् प्रत्ययाः इति उच्यन्ते यदा कृत् तद्धित इत्यादि भिन्नभिन्न प्रकाराः भवन्ति तेषु एकः यदा एतत् सर्वं वृत्ति इति उच्यते वृत्ति इत्युक्ते परार्थाभिधानं वृत्तिः इति अस्ति परार्थाभिधानं वृत्तिः वृत्त्यर्थावबोधकं वाक्यं विग्रहः इति अस्ति एकैकशब्दे परार्थाभिधानं भवति अर्थात् एकः धातु तस्मात् एकः प्रत्ययः भवति तस्मात् कश्चन भिन्नः अर्थः भवति तर्हि तत्र एते प्रत्ययाः वृत्तिं दर्शयन्ति अर्थात् भिन्नभिन्नवृत्तिं दर्शयन्ति
भिन्न भिन्न परार्थान् दर्शयति इति कृत् वा भवतु कृत् प्रत्ययाः भवन्तु तद्धितः वा भवतु समासः वा भवतु सनाद्यन्ताः वा भवन्तु एकशेषाः वा भवन्तु एते सर्वे वृत्तयः पञ्च तर्हि एतेषां पञ्चवृत्तीनां स्वभावः भिन्नः तर्हि कृत् प्रत्ययाः इति वस्तुतः कृत् इति किमर्थं कृत् इति वयं वदामः कृत् इति एका संज्ञा अस्ति कृत् इति एका संज्ञा अस्ति अर्थात पाणिनेः भिन्नासु संज्ञासु एका संज्ञा अस्ति तर्हि किमस्ति तत्र कृदतिङ् इति तत्र सूत्रम् अस्ति तस्य कृते कः नियमः कृत् प्रत्ययानां कृत् इति संज्ञा तर्हि कृत् संज्ञा विधायकं सूत्रमस्ति कृदतिङ् इति सूत्रम् कृदतिङ् इति सूत्रेण कृत् संज्ञा विधीयते एते सर्वे शब्दाः प्रत्ययाः यदा अस्माभिः इदानीं दृष्टाः एते सर्वे कृत् प्रत्ययाः कृत् संज्ञकाः प्रत्ययाः इति उच्यन्ते तत्र तिङ् भिन्नाः ये प्रत्ययाः धातुभ्यः विधीयन्ते तेषां कृत् इति संज्ञा वर्तते इति कृततिङ् इति सूत्रस्य अर्थः कृततिङ् इति सूत्रस्य एषः अर्थः तत्र किं भवति ये तिङ् शब्दाः तिङ् प्रत्ययाः भवन्ति तिङ् प्रत्ययान् विहाय अन्ये ये प्रत्ययाः भवन्ति धातुभ्यः धातोः इत्यधिकारे विधीयन्ते तेषां कृत् इति संज्ञा भवति अर्थात् एते सर्वे यथा तव्य प्रत्ययः भवतु अनिर् वा भवतु तव्यत् वा भवतु अग्रे यङ् क्यच् क्यश् एते सर्वे प्रत्ययाः कृत् संज्ञकाः तर्हि कृत् इति आचार्यस्य संज्ञा अस्ति कृत् इति एका संज्ञा अस्ति यदा तिङ् इति वस्तुतः किं भवति प्रत्याहारः अस्ति कृत् इति प्रत्याहारः नास्ति तिङ् इति प्रत्याहारः भवति किमर्थं तत्र तिप्तस्ति सिप्तस्तामिप्वस्मस् इति इड् वहि महिङ् इति ङकारपर्यन्तं तीतः आरभ्य महिङ् इत्यस्य ङकारपर्यन्तम् 18 प्रत्ययाः तेषाम् 18 प्रत्ययानां प्रत्याहारः अस्ति किं तिङ् प्रत्यङ् इत्युच्यते परन्तु अत्र तथा नास्ति अत्र कश्चित् कश्चन नाम अस्ति कश्चित् एवं कृत् इति एका संज्ञा भवति उदाहरणं तत्र यथा कृता कृतवतु तुमुन् शत्र शानच् तिन् इत्येवम् आदयः प्रायेण 30 कृतः प्रत्ययाः सन्ति इति अस्ति अस्माभिः अग्रे कौमुद्यां सिद्धान्तकौमुद्याम् एतेषां 30 प्रत्ययानां प्रयोगविषये अस्माभिः पठनीयम् अस्ति सामान्येन आचार्यः 500 सूत्रेण 500 पर्यन्तं सूत्रैः आचार्यः एतस्य विवरणं तत्र करोति कृत् प्रत्ययानां भिन्न भिन्न अर्थाः भवन्ति कृत् प्रत्ययानां भिन्न भिन्न अर्थेषु प्रयोगः भवति यदा कर्तृर्थे प्रयोगः भवति भिन्न भिन्न अर्थे तद् एकैकस्य यदा उदाहरणं प्रथममस्ति कर्तरि कृत् इति भवति कर्तरि कृत् अर्थात् कृत् प्रत्ययाः कर्तरि अर्थे विधीयन्ते कर्तृवाचकाः भवन्ति तत्र कर्तरि कृत् इति कर्मणि भावे च विधीयन्ते तदग्रे पश्यामः परन्तु इदं सामान्यं सूत्रं किं कृत् प्रत्ययाः कर्तरि अर्थे विधीयन्ते कर्तृबोधकाः भवन्ति इत्यर्थः उदाहरणं तत्र पश्यतु पाकं करोति इति एवं प्रयोगः कश्चन पाकं करोति तर्हि यः पाकं करोति सः इत्यर्थे पाचकः इति तर्हि तः कर्तृशब्दः कर्तृवाचकः शब्दः कर्तृर्थे तत्र कः प्रत्ययः भवति तत्र एकः कृत् प्रत्ययः अस्ति नुल् इति कृत् प्रत्ययः नुल् इति कृत् प्रत्ययः भवति नुल् इति कृत् प्रत्ययः तत्र कथं भवति पाकं करोति इति पच धातोः नुल् प्रत्ययः भवति नुल् प्रत्यये अनुबन्धलोपे वो इति अवशिष्यते णकारः इत्संज्ञकः भवति तत्र लकारः इत्संज्ञकः भवति वु इति अवशिष्यते तस्य वयं पठामः अग्रे युवोरनाकौ इति एकं सूत्रं युवोरनाकौ इति सूत्रेण तत्र अक आदेशः भवति चेत् पाचकः इति रूपं भवति
पाचकः इति न्वल् प्रत्ययान्तः शब्दः। पाचकः इति कर्ता अस्ति, कर्तृर्थे अस्ति। पाचकः इत्युक्ते यः पाकं करोति सः पाचकः इति कर्तृर्थे अयं प्रयोगः। द्वितीयः शब्दः अत्र दत्तः अस्ति पक्ता। पक्ता इति शब्दः तत्र दत्तः अस्ति। तत्र पच धातु, पच धातोः त्रिच् प्रत्ययः भवति। त्रिच् प्रत्ययः भवति चेत् तत्र पक्ता इति त्रिच्, तत्रापि पाकं करोति इत्येव अर्थे पक्ता इति भवति। पच धातु पाकविषयः, पाकं करोति अथवा पाकं कुर्वन् अस्ति इत्यादि। तदनन्तरं पुनः अपरः शब्दः अस्ति तत्र शत्रुप्रत्ययः। शत्रुप्रत्ययः भवति चेत् किं भवति? तत्र पच धातोः शत्रुप्रत्यये पचन् इति शब्दः भवति। पचन् इति शब्दः भवति। एवमेवं पच धातु उभयपदी अस्ति। पचते इत्यपि रूपम् अस्ति, पचति इत्यपि रूपम् अस्ति, उभयपदी अस्ति। उभयपदी अस्ति इति कृत्वा पच धातोः शत्रुप्रत्ययः अपि भवति, शानच् प्रत्ययः अपि भवति। सामान्यतः शत्रुप्रत्ययः परस्मैपदी धातुभ्यः, शानच् प्रत्ययः आत्मनेपदी धातुभ्यः भवति। तत्र यः उभयपदिनः भवन्ति तेभ्यः धातुभ्यः शत्रुप्रत्ययोऽपि भवति, शानच् प्रत्ययोऽपि भवति। तेन कारणेन सरलतायै तत्र पच इति उभयत्रापि उभयमपि भवति। पच धातोः शत्रुप्रत्यये पचन् इति शब्दः भवति। पच धातोः शानच् प्रत्यये तत्र किं भवति? पचमानः इति रूपं भवति। शानच् प्रत्यये पचमानः इति रूपं भवति। तर्हि एतत् कर्तरिकृत् इति अस्माकं विषयः। कर्तरिकृत् इति अस्ति। तदनन्तरम् इदानीं तत्र वस्तुतः अस्माकम् अध्ययने एवमस्ति, तत्र त्रिधा विभज्यते। कृदन्तप्रकरणस्य त्रिधा विभागः अस्ति। प्रथमः भागः कृत्यप्रकरणम् इति अस्ति। द्वितीयः भागः पूर्वकृदन्तप्रकरणम् इति अस्ति। तृतीयः भागः उत्तरकृदन्तप्रकरणम् इति अस्ति। एवं त्रिधा सिद्धान्तकौमुदीकारः कृदन्तप्रकरणस्य विभागं कृतवान् अस्ति। किं किं? तत्र कृत्यप्रकरणं, पूर्वकृदन्तप्रकरणम्, अनन्तरम् उत्तरकृदन्तप्रकरणम् इति तत्र विभागत्रयम्। तत्र प्रथमः भागः अस्ति कृत्यप्रकरणम् इति अस्ति। तस्मिन् विषये वयम् इदानीं किञ्चित् पश्यामः। कृत्याः इति, कृत्याः इत्युक्ते कृत्यप्रत्ययाः इत्यर्थः। कृत्यप्रत्ययाः इत्युक्ते तत्र एवमस्ति, कृत्प्रत्ययेषु केचन प्रत्ययाः कृत्यप्रत्ययाः इत्युच्यन्ते। केचन विशिष्टाः प्रत्ययाः कृत्यप्रत्ययाः इत्युच्यन्ते। तव्य, तव्य, तव्यत् इत्यादि प्रत्ययाः भवन्ति। तव्यदादयः केचन, कति प्रत्ययाः? सप्त प्रत्ययाः। सप्त प्रत्ययाः सन्ति। तेषां कृत्याः इति संज्ञा वर्तते। तेषां कृत्याः इति तेषां नाम, कृत्य इति तेषां नाम अस्ति, संज्ञा अस्ति। ते प्रत्ययाः यथा, के प्रत्ययाः तत्र भवन्ति इति पश्यामः वयं। तव्य, तव्यञ्च, तव्यतं चैव, अनीयर, केळिमरौ तथा, यतं न्यतं क्यपं चापि कृत्यान् सप्त प्रचक्षते इति अस्ति। एते सप्त एव प्रत्ययाः कृत्यप्रत्ययाः। तव्य, तव्यत्, अनीयर, केळिमर, यत्त, न्यत्त, क्यप्प इति सप्त प्रत्ययाः कृत्यान् प्रचक्षते इति तत्र कृत्यप्रत्ययाः इति उच्यन्ते। एतेषां प्रयोगे विशिष्टनियमः अस्ति। तर्हि पश्यतु एकवारं, भवतां सरलोपायेन अवगन्तुम् एतत् अत्र दर्शितमस्ति। एते कृत्याः प्रत्ययाः तव्य, तव्यत्, अनियर, एळिमर, यत्त, न्यत्त, क्यप्। एतेषां यदा वयम् उक्तवन्तः पूर्वं कर्तरि कृत् इति उक्तवन्तः, अर्थात् सर्वे कृत्प्रत्ययाः कर्तरि प्रयुज्यन्ते। सर्वे प्रत्ययाः, सर्वे कृत्प्रत्ययाः कर्तरि प्रयुज्यन्ते इति उक्तम्। परन्तु कुत्रचित् भेदः अस्ति अर्थे। कृत्यप्रत्ययानां प्रयोगः एतेषु अर्थेषु भवति। कुत्र कुत्र, कस्मिन् कस्मिन् अर्थे?
भावार्थे भावः कर्म प्रैषः अतिसर्गः प्राप्तकालः इति एषु अर्थेषु कृत्यप्रत्ययानां प्रयोगः भवति। भावः भावार्थे कर्मार्थे प्रैषार्थे अतिसर्गार्थे प्राप्तकालार्थे इति एतेषु अर्थेषु कृत्यप्रत्ययानां प्रयोगः भवति। यदा वयं पश्यामः तत्र भावार्थे कथं प्रयोगः भवति इति पश्यतु। भावार्थे कृत्याः अकर्मकेभ्यः धातुभ्यः भावार्थे कृत्यप्रत्ययाः भवन्ति। अकर्मकेभ्यः धातुभ्यः किं भवति? भावार्थे कृत्यप्रत्ययाः भवन्ति। भावं दर्शयति। तत्र यथा त्वया एधनीयम् इति भवति। तत्र कर्मणि एव प्रयोगः भवन्तः जानन्ति। कदा कर्मणि प्रयोगे यदा भवति तथैव क्रियास्वरूप क्रियाविशेषणमपि तत्र भवति कृत्यप्रत्ययानां प्रयोगे। यदा अपरं यदा त्वया एधनीयम्, एधनीयम् इत्युक्ते तत्र वर्धनीयम् इत्यर्थे त्वया एधनीयम्। पुनः किमस्ति? अपरं पश्यतु। विकासम् इच्छता छात्रेण अहर्निशं जागरणीयम्, अहर्निशं जागरणीयम् इति अस्ति। तत्र एते सर्वे भावार्थे तत्र प्रयोगः। कर्मार्थे पश्यामः। कर्मार्थे एवमस्ति कृत्याः सकर्मकेभ्यः धातुभ्यः कर्मार्थे कृत्यप्रत्ययाः भवन्ति। यदा उदाहरणं त्वया ग्रन्थः पठनीयः इति अस्ति। त्वया ग्रन्थः पठनीयः। यत्र पठनीयः इति कृत्यप्रत्ययान्तः शब्दः, तत्र ग्रन्थः इति कर्म। तदनन्तरं तर्हि तत्र कस्य पठनीयः इति शब्दः कस्मिन् अर्थे प्रयुक्तः? ग्रन्थः पठनीयः इति कर्मार्थे तत्र प्रयोगः अस्ति। ग्रन्थः इति कर्म, तर्हि कर्मार्थे तत्र पठनीयः इति प्रयोगः। त्वया ग्रन्थः पठनीयः। अपरन्तु शान्तिम् इच्छता जनेन क्रोधः हेयः, हेयः इति प्रयोगः। हेयः इति कृत्यसंज्ञा अस्ति। शान्तिम् इच्छता जनेन किं करणीयं? क्रोधः हेयः इति तत्र अस्ति। प्रैषार्थः भवति। इदानीम् अर्थद्वयः भावार्थः कर्मार्थः प्रैषार्थः। प्रैषः इत्युक्ते सामान्यतः कनिष्ठानां कस्मिंश्चित् कार्ये नियोजनं प्रैषः। प्रैषः इति तदा तस्मिन् अर्थे वदति। अस्माकम् अपेक्षया ये कनिष्ठाः तेषां कार्ये नियोजनम् इति प्रैषः। प्रैषः इत्यस्य सः अर्थः। यदा उदाहरणं कश्चन तत्र तत् चित्रं दृष्ट्वा भवन्तः अवगन्तुं शक्नुवन्ति। त्वया पेयम् आनीतव्यं। यदा वयं गृहे यः 80 वर्षीयः वृद्धः भवति तं न वदामः भवान् गत्वा किञ्चित् चायम् आनयतु इति। यदा बालकः भवति 8 वर्षीयः तं वदति भवान् जलम् आनयतु। त्वया पेयम् आनेतव्यम् इति। तर्हि प्रैषः तत्र अर्थः। त्वया अत्र स्थातव्यं, त्वया सम्मार्जनं करणीयम् इत्यादि वाक्यानि तत्र उदाहरणानि। अत्र सर्वत्र प्रैषः अर्थः अस्ति। अर्थात् तत्र नियोजनं, कार्ये नियोजनं। कार्ये नियोजनम् इति तत्रापि अस्माकम् अपेक्षया ये कनिष्ठाः भवन्ति तेषां कार्यनियोजनम् इति अर्थः तत्र। अतिसर्गार्थः। अतिसर्गार्थे कृत्यप्रत्ययाः। यदा इच्छामनुसृत्य कार्यं कर्तुं कस्मैश्चित् अनुमतिः दीयते इति अतिसर्गः। यदा कामचारानुज्ञा इति वदति। कामचारानुज्ञा इत्युच्यते। कामचारानुज्ञा इति सामान्यतः अपरः एकः शब्दः तस्य कृते अस्ति। तत्र एवमस्ति, इच्छामनुसृत्य कार्यं कर्तुं शक्नोति। यदि भवन्तः इच्छन्ति चेत् कुर्वन्तु, न इच्छन्ति चेत् न इति। इच्छामनुसृत्य कार्यं कर्तुं कस्मैश्चित् अनुमतिः दीयते इति अतिसर्गः। त्वया दुग्धं पातव्यं, भवन्तः पातव्यम् इति अस्ति। तत्र अस्ति करणीयं, परन्तु यदि न करोति चेत् किमपि कर्तुं न शक्यते। यदा त्वया दुग्धं पातव्यं, यदा स्वास्थ्यरक्षणाय भवत्या प्रातः धावनं करणीयम् इति अहम् इतः वक्तुं शक्नोमि। 5 वादने उत्तिष्ठन्तु, व्याकरणवर्ग उपवेशनात् पूर्वम् एकवारं भ्रमणं कृत्वा आगच्छन्तु, शरीरम् उष्णं करोतु, तर्हि अवगमने इतोपि उत्साहः भवति। परन्तु तत् केवलमेवमस्ति, तद् अतिसर्गः। तत्र अतिसर्गः केवलं वक्तुमेव शक्नोमि।
स्वास्थ्यरक्षणाय भवत्या प्रातः धावनं करणीयम् इति तत्र प्रयोगः। एवम् एतत् सर्वम् अतिसर्गः। प्राप्तकालः इति अस्ति, यस्य कार्यस्य समयः सम्प्राप्तः तत् कार्यं प्राप्तकालार्थकम् इति कथ्यते। यदा इदानीं त्वया इदानीं धावनीयं, धावितव्यं, यदा बस् यानस्य आगमनकालः तर्हि किं करणीयं भवति, कालः इदानीम् आगतः, प्राप्तकालः भवति, तस्मिन् सन्दर्भे एतस्य प्रयोगः भवति, त्वया इदानीं धावितव्यम्। अर्थात् तत्र यदा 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 तत्र इदानीं समयः अभवत्, तत्र शीघ्रातिशीघ्रं प्राप्तव्यं, तर्हि किं, त्वया इदानीं धावितव्यं, भवता शयनं त्यक्तव्यं। 6:30 वर्गः भवति, तर्हि मिनिमं तु 6:00 तु शयनं त्यक्तव्यं भवति, भवता शयनं त्यक्तव्यम् इति तत्र अस्ति प्राप्तकालः। अर्हार्थे कृत्याः, अर्हार्थे भी भवन्ति, तत्र अर्हतां दर्शयति तत्र कुत्रचित्। यदि योग्यः कर्ता वाच्यः भवति तर्हि तत्र अर्हे अर्थे भी कृत्याः भवन्ति। यदा रामः यदा तत्र किं यदा तत्र किमस्ति किमस्ति तस्य सीतास्वयंवर अस्ति, तत्र एतदस्ति खलु, तस्य धनोः तत्र भञ्जनं कृतवान्, तर्हि तत्र सः अर्हः जातः विवाहार्थं सीतायाः। तर्हि पश्यतु, त्वया सीता वोढव्या इति अस्ति, सः अर्हः अस्ति, तस्य कृते अर्हतां दर्शयति। तत्र त्वया सीता वोढव्या इति तत्र अर्हतां दर्शयति। पश्यतु, अत्र समुद्रं भवता समुद्रः लङ्घनीयः, भवता समुद्रः लङ्घनीयः इति अस्ति। तत्र हनुमान् तदर्थं योग्यः, तत्र समुद्रलङ्घनार्थं सः योग्यः, तेन कारणेन तत्र अर्हतां दर्शयति। यदा योग्यः कर्ता अस्ति सः योग्यतां दर्शयति तस्य, तेन कारणेन तत्र किमस्ति, तत्र लङ्घनीयः इति प्रयोगः कृतः। लङ्घनीयः इति प्रयोगः एतदाधारेण कृतः, हनुमान् तस्य कृते योग्यः कर्ता अस्ति इति अर्हार्थे। तर्हि अर्हार्थः, प्राप्तकालार्थः, अतिसर्गार्थः, प्रैषार्थः, कर्मार्थः, भावार्थः इति एतेषां प्रयोगाः। एतेषु अर्थेषु एतेषां कृत्यप्रत्ययानां प्रयोगः भवति इति सामान्यतः एतस्य विवरणम्। इतोपि वयं पश्यामः, शक्त्यर्थेऽपि कृत्यप्रत्ययानां प्रयोगः भवति। शक्त्यर्थे, यदा शक्त्यर्थे गम्यमाने धातोः कृत्याः भवन्ति, शक्त्यर्थे गम्यमाने धातोः कृत्याः भवन्ति इति अस्ति। यथा त्वया खलु भारः वोढव्यः, त्वया खलु भारः वोढव्यः इति तत्र शक्यता अस्ति, शक्यार्थः अस्ति, तत्र शक्तिं दर्शयति। शक्त्यर्थे गम्यमाने तत्र धातोः कृत्याः भवन्ति इति। त्वया खलु भारः वोढव्यः, भवता पर्वतारोहणं कर्तव्यम्, अर्थात् भवते शक्तिः अस्ति, शक्त्यर्थे गम्यमाने। यदि कमपि दुर्बलं स्वीकृत्य तं वदामः न, भवता पर्वतारोहणं कर्तव्यम् इति वयं वक्तुं न शक्नुमः। यः फिट् अस्ति तं वदामः पर्वतारोहणं कर्तव्यम् इति। तर्हि इदानीं वयं पश्यामः, तत्र धातवः, धातूनां किञ्चित् स्वभावपरिचयं दर्शयामि अहं, कारणम् अग्रे गत्वा आकारान्तधातवः, ईकारान्तधातवः, ईकारान्त इति अस्माकं प्रक्रियानिमित्तम् अस्माभिः धातूनां भिन्नभिन्नस्वरूपे धातवः द्रष्टव्याः भवन्ति। तत्र आकारान्तधातूनां विषये कश्चन भिन्नः नियमः भवति, इकारान्तधातूनां नियमः भिन्नः भवति, ईकारान्तधातूनां नियमः भिन्नः भवति इत्यादि दृष्ट्या अस्माभिः किञ्चिदेवं धातूनां पश्यतु। आकारान्तधातवः इत्युक्ते पा, स्ना, दा इत्यादयः। इकारान्तधातवः एते सर्वे अजन्ताः धातवः। यदा प्रथमं पश्यतु, आकारान्तः पा, स्ना, दा। इकारान्तधातवः इत्युक्ते चि, जी, क्षि इत्यादयः। तदनन्तरं किमस्ति अग्रे, ईकारान्तधातवः। ईकारान्तः के भवन्ति, नी धातु, भी, क्री। उकारान्तः द्रु, स्नु, हु इत्यादयः। उकारान्तः भू, लू, पू इत्यादयः। ऋकारान्ताः ऋ, ह्र, कृ, धृ इत्यादयः। ऋकारान्तः तत्र धृ, वृ, भृ इत्यादयः।
एजन्ताः धे शो ग्लै तर्हि एते सर्वे एवं भवन्ति। तदनन्तरं पुनः अदुबधाः इति धातवः भवन्ति। तदग्रे सूत्रेषु अदुबधा इति भवति। अदुबध इत्युक्ते ह्रस्वः अकारः उबधायां भवति, तादृशः धातवः अदुबधा इति। अहं बुद्ध्या एव एतत् सर्वं वदामि। अग्रे शास्त्रपठनकाले तत्र अदुबधा उकारान्त एतेषां सर्वेषां तत्र अस्माकं विनियोगः भवेत्। तर्हि अदुबधा इत्युक्ते ह्रस्वः अकारः उपधायां भवति, तादृशः धातवः अदुबधाः। यथा उदाहरणं पश्यतु, त्रप इति धातु। त्रप इति धातोः अन्तिमः वर्णः पकारः, अन्तिमः उपधा, तत्र पकारः अन्तिम अल्, ततः पूर्वतनस्वरः अकारः। त्र अनन्तरं प, एतयोः द्वयोः मध्ये अकारः प इति अन्तिमः वर्णः, तस्मात् पूर्ववर्णः उपधा, तर्हि तत्र अकारः, तर्हि ह्रस्वः अकारः, तर्हि अदुबधः। तप, तप इति अस्ति। तप इत्यत्रापि एवमेवं भवति, पकारः अन्तिमः, ततः पूर्वतनस्वरः ह्रस्वः अकारः, तेन कारणेन तप इति भवति। गम, गम धातु अदुबध, अदुबध मकारपूर्वस्वरः अकारः। नम धातु, नम धातु, नम धातु अदुबध किमस्ति, मकारपूर्वस्वरः अकारः। इतुबधा इति धातवः भवन्ति। इतुबध धातूनां भिन्ननियमाः भवन्ति, इतुबधाः भवन्ति। तर्हि उदाहरणाय क्षिप, पकारपूर्वं स्वरः इकारः, तदनन्तरं पुनः तिप्, पकारपूर्वं स्वरः इकारः, लिप्, पकारात् पूर्वं स्वरः इकारः। एते सर्वे इतुबधाः धातवः। उदुबधाः इति धातवः सन्ति। उदुबधाः धातवः इत्युक्ते तत्र किमस्ति, बुध, लुप, युथ इत्यादयः। ऋतुपधाः इति धातवः भवन्ति, सृज, मृज, वृथ इत्यादयः। तत्र ज पूर्वं ऋ, ज पूर्वं ऋ, ध पूर्वम् एतत्। पुनः अन्ये ऋतुपधाः, तदनन्तरम् अवशिष्टाः तत्र भवन्ति। एतत् सर्वं विहाय केचन धातवः भवन्ति, प्रच्छ, मन्थ, त्वक्ष इत्यादयः। एते सर्वे किमर्थम् अहम् एतत् दत्तवान् इत्युक्ते आकारान्तधातुतः आरभ्य ऋतुपधपर्यन्तं धातूनां विशेषनियमाः अग्रे भवन्ति। तद् दर्शयितुं तत्र अग्रे पुनः तदर्थं किञ्चित् सरलतायै एतेषां धातूनाम् अहं परिचयं कारितवान्। पश्यतु, अत्र एवमस्ति एकः प्रयोगः। तत्र तव्यप्रत्ययस्य कर्तव्यमेव कर्तव्यं प्राणै कण्ठगतैरपि। पश्यतु, एतत् सर्वं भवतां किञ्चित् यदा श्लोकेषु कथं भवति प्रयोगः पश्यतु। उत्थातव्यं जागृतव्यं योक्तव्यं भूतिकर्मसु भविष्यत्येव मनः कृत्वा सततम् अव्यथैः इति अस्ति। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यं, वचने का दरिद्रता वक्तव्यम् इति अस्ति। यदा तत्र एकः प्रत्ययः अस्ति, तव्यप्रत्ययः, तव्यत् प्रत्ययः इति सूत्रं वयम् अनन्तरं पश्यामः। तव्यत् तव्यानीयर इति सूत्रं भवति, सूत्रविषयान् पश्यामः। केवलं तव्यकृत्यप्रत्ययानां किञ्चित् परिचयं कारयामि। ये ये प्रत्ययाः भवन्ति, पूर्वम् अस्माभिः उक्तं तेषां प्रत्ययानां किञ्चित् परिचयः अत्र भवति, कथं तेषां स्वरूपं भवति इति। तव्यप्रत्ययस्य पूर्णमुक्त्वा अहं ग्रन्थस्य आरम्भं करिष्यामि। सर्वेभ्यः धातुभ्यः भवतः, अर्थात् तव्यप्रत्ययः अनन्तरं तव्यत् इति, तद् केवलं स्वरनिमित्तं तत्र तकारः अस्ति। अन्यथा उभयोरपि प्रत्ययोः रूपाणि समानानि। यथा तव्यप्रत्ययस्य अनन्तरं तव्यत् इति प्रत्ययस्य च रूपाणि, निष्पन्नरूपाणि समानानि भवन्ति। तर्हि किमर्थं पुनः तकारः इति प्रश्नः भवति। तत्र तिप् भवति चेत् तत्र तकारस्य इत्संज्ञाकरणेन स्वरे भेदः भवति। यथा उदात्त अनुदात्त स्वरितभेदेषु तत्र भेदः भवति इति बहवः अनुबन्धाः स्वरनिमित्तमपि भवन्ति। तर्हि तत्र तकारः इत्यस्ति, सः तकारः स्वरनिमित्तम् अस्ति। तेन प्रक्रियायां सिद्धरूपे भेदः न भवति। तव्य इति तव्यत् इति द्वयोरपि समानं रूपमेव भवति, तत्र रूपे भेदः न भवति।
सर्वेभ्यः धातुभ्यः भवतः इत्युक्ते तव्यप्रत्ययः अनन्तरं तव्यत् इति द्वौ प्रत्ययौ सर्वेभ्यः धातुभ्यः भवति। तत्र एव कुत्रचित् विशिष्टधातुभ्यः भवति, सर्वे प्रत्ययाः सर्वधातुभ्यः न भवति, कुत्रचित् विशेषः भवति, परन्तु अत्र तथा नास्ति। तव्यप्रत्ययः अनन्तरं तव्यत् प्रत्ययः सर्वेभ्यः धातुभ्यः भवतः। तदनन्तरम् एतौ आर्धधातुकप्रत्ययः, एतौ आर्धधातुकप्रत्ययौ स्तः, तदा तत्र मुद्रणदोषः जातः। एतौ आर्धधातुकप्रत्ययौ स्तः। आर्धधातुकप्रत्ययपरे यानि गुणादिकार्याणि उच्यन्ते तानि सर्वाणि अत्र धातोः भवन्ति। अर्थात् वयं पूर्वम् उक्तवन्तः गुणः, लघुपथगुणः इत्यादि वयं पूर्वं दृष्टवन्तः, तत्सर्वं किं भवति अत्रापि भवति। तव्य तव्यत् प्रत्ययस्य इडागमः भवति। कारणं तव्य इति अस्ति, वलादि अस्ति, हलादि प्रत्ययः वलादि प्रत्ययः अस्ति, तेन कारणेन तत्र इडागमः भवति। तव्यतः अन्त्यतकारस्य इत्संज्ञा भवति, प्रयोगे तव्य इति श्रूयते। पूर्वमहम् उक्तवान् तव्य इत्यस्य तकारस्य लोपः भवति तव्यत्, प्रयोगे तु तव्य इत्येव श्रूयते। सकर्मकेभ्यः धातुभ्यः कर्मार्थे तव्य तव्यत् प्रत्ययः भवति। अकर्मकेभ्यः धातुभ्यः भावार्थे तव्य तव्यत् प्रत्ययः भवति इति अस्ति। कर्मार्थे विद्यमानस्य तव्य तव्यत् प्रत्ययस्य त्रिषु लिङ्गेषु अपि प्रयोगः भवति। कर्मार्थे किमर्थम् इत्युक्ते तत्र प्रयोगः करणीयः, विद्यालयः गन्तव्यः, यथा एवं भवति, शाला गन्तव्या इत्यादि प्रयोगः, पुस्तकम् आनेतव्यम् इति भवति। तत्र कर्मणः लिङ्गानुसारं तत्र प्रयोगे भेदः भवति। यदा कर्मवाचकः शब्दः पुल्लिङ्गः अस्ति चेत् अत्रापि पुल्लिङ्गं भवति, अत्र स्त्रीलिङ्गे अस्ति चेत् अत्रापि स्त्रीलिङ्गं भवति, नपुंसकलिङ्गम् अस्ति चेत् अत्रापि नपुंसकलिङ्गं भवति कर्मणि प्रयोगे। कारणं तत्र कर्मणि प्रयोगे तत्र क्रियाविशेषणं कर्माधारितं भवति। कर्मणः लिङ्गवचनानुसारं तत्र क्रियाविशेषणस्यापि लिङ्गवचनानि भवन्ति। भावार्थे विद्यमानस्य तव्यत् प्रत्ययान्तस्य नपुंसि प्रयोगः भवति, नपुंसकलिङ्गे प्रयोगः भवति सर्वदा। किमर्थं तत्र तु केवलं नपुंसकलिङ्गे एव भावार्थे प्रयोगाः भवन्ति इति कृत्वा तथा भवति। यदा उदाहरणाय आकारान्ताः धातवः इति, अहम् आदौ किमर्थम् आकारान्तधातूनां विषये उक्तवान् इति इदानीं भवन्तः ज्ञातुं शक्नुवन्ति। तर्हि पश्यतु, तत्र आकारान्तधातवः भवति चेत् पाधातोः तव्यप्रत्ययः भवति, तर्हि पातव्य इति भवति। यदा तत्र त्रिषु लिङ्गेषु तस्य प्रयोगः भवति, पातव्यः, पातव्या, पातव्यं। धातु भवति चेत् तव्य इति भवति, दातव्यः, दातव्यं। धातु धातव्यः, धातव्यं। हा धातु एव भवति, हातव्यः, हातव्यं। ज्ञातव्यः, ज्ञातव्यम् इति। स्नाधातु तव्यप्रत्यये तु सामान्यतः भावे एव प्रयोगः भवति, स्नातव्यम् इति। स्थाधातु स्थातव्यम् इति भवति। तत्र एतादृशाः प्रयोगाः भवन्ति। इकारान्तवः धातवः अपि भवन्ति। इकारस्य धातोः तत्र गुणः भवति, तेन किं भवति, एकारः भवति। एकारस्य अचिपरे अय इति आदेशः भवति। तर्हि जी धातु यदा उदाहरणं पश्यामः, जी धातु भवति चेत् जीतव्य भवति, तदनन्तरम् इकारस्य एकारः भवति चेत् जेतव्य इति रूपं भवति, तर्हि जेतव्य इति भवति। श्री धातु तव्यप्रत्ययः, तत्र तु इडागमः अपि भवति, तत्र किं भवति, श्रे इति भवति, तदनन्तरं श्रय इति भवति, श्रयितव्यम् इति भवति। एतत् कथं भवति इति वयं तत् पश्यामः। इदानीं भवता केवलं द्रष्टव्यम् एतत्, एवमेवं रूपाणि भवन्ति इत्येव। एतस्य कः नियमः कथं भवति तत्सर्वं वस्तुतः अस्माकम् अग्रिम अध्ययनस्य विषयः। इदानीं